नमः पार्वतीपतये हर हर महादेव। आइए भगवान भोलेनाथ का पूजन प्रारंभ करते हैं। अपने तन और मन को भगवान के चरण कमलों में लगाते हुए भगवान भोलेनाथ का पूजन प्रारंभ करते हैं। हरि ओम मा अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सवाह्याभ्यन्तरः शुचिः। पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु पुनातु पुण्डरीकाक्षः। पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः पुनीहि मा। आचम्यो ॐ केशवाय नमः। केशवं पुनातु। ॐ माधवाय नमः। माधवं पुनातु। ॐ नारायणाय नमः। नारायणं पुनातु। ॐ गोविन्दाय नमः इति हस्तौ प्रक्षाल्य। ॐ गङ्गायै नमः। ॐ यमुनायै नमः। ॐ सरस्वत्यै नमः। ॐ मन्दाकिन्यै नमः। ॐ ऐं आत्मतत्त्वं शोधयामि नमः स्वाहा। ॐ ह्रीं विद्यातत्त्वं शोधयामि नमः स्वाहा। ॐ क्लीं शिवतत्त्वं शोधयामि नमः स्वाहा। ॐ ऐं ह्रीं क्लीं सर्वतत्त्वं शोधयामि नमः इति हस्तौ प्रक्षाल्य। भाले स्वस्ति तिलकम्। ॐ आदित्या वसव रुद्रा विश्वे देवा मरुद्गणाः तिलकं ते प्रयच्छन्तो धर्मकामार्थसिद्धये। स्वस्तिस्तु या विनाशाख्या पुण्यधर्मकल्याणवृद्धिदा विनायकप्रिया नित्यं तां च स्वस्तिं ब्रुवन्तु नः। यथीमां वाचं कल्याणीमावदानि जनेभ्यः ब्रह्मराजन्याभ्यां शूद्राय चार्याय च स्वाय च रणाय च। ॐ श्रीश्च ते लक्ष्मीश पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तं मा ईशरन्निषाणां महिषाणां सर्वलोकं महिषाणो। ॐ दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्त्वाय अथो दीर्घशरदः शतं। शिखास्पर्शः। ॐ मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वे सुरीखः मानो वीरा रुद्रभामिनो बधिहविष्मन्तः सदमित्वा हवामहे। हस्तौ प्रक्षाल्य। रक्षाबन्धनं मा ॐ येन बद्धो बली राजा दानवेन्द्रो महाबलः तेन त्वां प्रतिबध्नामि रक्षे माचल यदा बध्नान् दाक्षायणा हिरण्यगुं सतानि कायसुमनस्यमानाः तन्म आवधनामि शतशारदाय युष्माञ्जरदष्टिर्यथा सम्मा रोगानसीसानपंसितोष्टा रोष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितानां। आश्रितायाश्रयतां प्रयान्ति। देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। ॐ भूर्भुवः भगवती नमो नमः। हस्ते अक्षतपुष्पाणि गृहीत्वा स्वस्तिवाचनम्। हरिः ॐ मा आनो भद्राः कृतवो यन्तु विश्वतो दधासो अपरीताशवद्भिदाः देवानो यथा सर्वव्रते असन्नप्रायो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जो यतां देवानाग्वं सख्यमपसेदिमा वयं देवान आयोः प्रतिरन्तु जीवसि तान् पूर्वयानि विदाहो महे वयं भगं मित्रमदितिं दक्षमस्त्रिधां अर्यम वरिष्ठनेमिः स्वस्ति नो बृहद्वतिर्दधातु प्रेखदस्वा मरुतः प्रश्निमातरः सुभञ्जावानोऽभिदतेषु जगमायाः अग्निर्जिह्वा मानवाः सुरचक्षसो विश्वे नो देवाय भैषागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवाग्वंशस्तनूभिर्वसेमहि देवहितं जदायुः शतमेनु शरदो अन्ति देवा यत्रा न चक्रा जरसन्तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मर्यारीरिखता अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता शपिता शपुत्रः विश्वे देवायदितिः पञ्चजनायदितिर्जातमदितिर्जनिर्वम् द्यौः शान्तिरन्तरिक्षग्वं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः शामा शान्तिरेधि यतो यतः शमीयसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव। सवितदुरितानि पराशुभ यद्भद्रा तन्नाशुभ। शान्तिः शान्तिः सुशान्तिर्भवतु। वामहस्ते अक्षतान् गृहीत्वा दक्षिणहस्तेन अर्चयेत। नहीं, अक्षत। ॐ स्वस्ति श्रीमङ्गलमहागणाधिपतये नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ सचीपुरन्दराभ्यां नमः। ॐ मातृपितृचरणकमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ वास्तुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। एतत् कर्म प्रधान भगवान् श्री शाम्ब सदाशिवाय नमो नमः। पुण्यं पुण्याहं दीर्घमायुरस्तिति भवन्तो ब्रुवन्तो पुण्यं पुण्याहं दीर्घमायुरस्तु। पुनः हस्ते अक्षत पुष्पाणि गृहीत्वा भगवान गणेश जी के नामों का स्मरण करिएगा, प्रणाम करिएगा। ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् कुर्यादपि। पूजारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नः तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनोहरिः। तदेव लग्नं सुदिनां तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते त्रियुगस्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भवति ध्रुवानीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृतिः सकलकल्याणं भाजनं यत्र जायते पुरुषमतमजं नित्यं व्रजामि शरणं हरि। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिसन्तु नासिद्ध्यं ब्रह्मेशान जनार्दनः। विश्वेशं माधवं ढुण्ढिं दण्डपाणिं च भैरवं वन्दे काशी गुहां गङ्गां भवानी मणिकर्णिकां। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये। सर्वकार्य अर्थसिद्धयेत सिद्धश्रीमन्महागणाधिपतये नमः। संकल्पः। हरिः ओम। मा तिथिर्विष्णुर्तथा वारो नक्षत्रं विष्णुरेव च। योगश्च करणं चैव सर्वं विष्णुमयं जगतो। 3 बार बोलिएगा ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः। हरिः ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्राह्मणोऽह्नि द्वितीयपरार्धे श्रीश्वेतवाराहकल्पे जम्बुद्वीपे वैश्वतमन्वन्तरे 28तमे युगे कलियुगे कलिप्रथमचरणे भूर्लोके भरतखण्डे भारतवर्षे आर्यावर्तान्तर्गते ब्रह्मवर्तैकदेशे पुण्यप्रदेशे उत्तराखण्डक्षेत्रे ऋषिकेशधाम्नि गङ्गायास्तटे श्रीरामकिङ्करकुटीराश्रमे भगवतः शाम्ब सदाशिवसन्निधौ नलनाम शुभसंवत्सरे उत्तरायणे रवौ ग्रीष्म ऋतुः महामाङ्गल्यप्रदमाशानाम् उत्तमे मासि शुभे पुण्यपवित्राषाढमासे शुभे शुक्ले पक्षे पूर्णिमायां शुभपुण्यपर्वणतिथौ सायङ्कालीनवेलायां बुधवासरान्वितायां मा पूर्वाषाढा नक्षत्रे धनुराशिस्थिते श्रीचन्द्रे मिथुनराशिस्थे श्रीसूर्ये मीनराशिस्थे श्रीदेवराजगुरौ शेषेषु ग्रहेषु यथा यथा राशिस्थानि स्थितेषु षत्सु एवं ग्रहगुणगण विशेषण विशिष्टायां शुभपुण्यपर्वणितिथौ अद्य अमुक गोत्रः, अपने अपने गोत्र का नाम, अपना नाम आप बोलिएगा। सपत्नी को हम सभी लोग मन में बोलते रहिएगा। मम आत्मनः श्रुति स्मृति पुराणोक्तो शास्त्रोक्तो वेदोक्तो पुण्यो फलो प्राप्ति कामः अप्राप्तो लक्ष्मी प्राप्त्यर्थं प्राप्तो लक्ष्म्या चिरकालो संरक्षणार्थं मम सकलो मनो ईप्सितो कामना सिद्ध्यर्थं इह जन्मनि जन्मान्तरेव सकल दुरित उपशमन पूर्वकं समस्त आधि व्याधि जरा पीड़ा मृत्यु परिहार द्वारा आयु आरोग्य ऐश्वर्य अभिवृद्धि अर्थं भगवतः शाम्ब सदा शिवचरणकमलयोः अविचल अविच्छिन्न अखंड भक्ति प्राप्ति पूर्वकं श्री सद्गुरुदेवता प्रीत्यर्थं दैहिक दैविक भौतिक त्रिविध पाप ताप संताप शमनार्थं सूर्यादि नवग्रहाणाम् अनुकूलता संसिद्ध्यर्थं इंद्रादि दशदिक्पाल देवता प्रसन्नार्थं धर्म अर्थ काम मोक्षेति चतुर्विधि पुरुषार्थ सिद्ध्यर्थं मम समस्त परिवारजनानां शरीरे आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं समस्त भक्तजनानां कल्याणार्थाय भगवतः शाम्ब सदा शिव पूजन पूर्वक रुद्राभिषेकाख्य कर्माहं करिष्ये। ॐ जाग्रतो दूरमुदैति दैवं तदुषुप्तस्य तथैवैति दूरङ्गमज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। कृतसङ्कल्प संसिद्धिरस्तु। वामहस्ते गौर सरस्वान गृहीत्वा बाएं हाथ में पीली सरसों लेकर के दाहिने हाथ से ढक लीजिएगा। हरि ओम मा रक्षोहा विश्वचरखणिरभियो निमयो हति द्रोणी सदस्तमाशदत। थोड़ा थोड़ा पीली सरसों दसों दिशाओं में छोड़ना है। पहले पूरब से प्रारंभ करना है, पूरब में, फिर कोनों में, फिर दक्षिण, ऐसे क्रमशः। ओम पूर्वी रक्षतु बाराह आग्नेयां गरुडध्वजः दक्षिणे पद्मनाभस्तु नैऋत्यां मधुसूदनः पश्चिमे पातु गोविन्दो वायव्यां तु जनार्दनः उत्तरे श्रीपति रक्षेत् ऐशान्यां तु महेश्वरः ऊर्ध्वं गोवर्धनो रक्षेत् हेधोऽनन्तस्तथैव च रक्षाहीनं तु यस्थानं रक्षति सोममाधिधृक् अपक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषामवरोधेन पूजा कर्म समारभेत। नेत्रे उदक स्पर्शा, अपने बाएं हाथ में थोड़ा सा जल रख करके दाहिने हाथ की अनामिका और मध्यमांगुली से आंखों में थोड़ा जल लगा लीजिए। दृष्टिदोष निवारणार्थे नेत्रे उदक स्पर्शः। हस्तौ प्रक्षाल्यो। ततः कर्मपात्रपूजनं किञ्चिदक्षतपुञ्जोपरि कर्मपात्रं सम्मुखे संस्थाप्य ततः अनामिकया कलशं स्पृशेत कर्मपात्रं स्पृशेत। ॐ तत्त्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोधिर्षगुं समानयायो प्रमोखीः क्राङ्कितकवचेन सूर्यमण्डला सर्वाणि तीर्थानि आवाह्य कवचेन अङ्गुष्ठ्य अस्त्रेण संरक्ष्य धेनवा अमृतीकृत्य मत्समुद्राम् आच्छाद्य ॐ बं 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 वरुणाय नमः इति अष्टवारमभिमन्त्रयेतो चतुर्दिक्षु चतुर्वेदान् पूजयेतो। ॐ पूर्वे ऋग्वेदाय नमः, ऋग्वेदं पूजयामि। पश्चिमे सामवेदाय नमः, सामवेदं पूजयामि। पश्चिमे सामवेदाय नमः, सामवेदं पूजयामि। उत्तरे अथर्ववेदाय नमः, अथर्ववेदं पूजयामि। कलशस्य मध्ये अपां पतये वरुणाय नमः, वरुणं पूजयामि। नमामि गङ्गे तव पादपङ्कजं सुरासुरैर्वन्दितदिव्यरूपं भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण सदा नराणां। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। गङ्गादितीर्थदेव्यै नमो नमः। प्रार्थनापूर्वकं नमस्करोमि। ततः तस्मादुदकादुदकं गृहीत्वा शुद्धजलं परिपूर्य स्वात्मानं सम्प्रोक्षयेत। पुनन्तु मा देव जनाः, पुनन्तु मनसा धियः, पुनन्तु विश्वाभूतानि जातवेदः पुनीहि मां। देवपूजनकाले तु यानि यानि च वस्तूनि वस्तूनि सौभाग्यानि पवित्राणि भवन्तु वै। हस्ते जलमादाय विनियोगः। ॐ पृथ्वीति मन्त्रस्य मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आसन पवित्रकरणे विनियोगः। पृथ्वी माता को अपने सामने स्पर्श करिए दोनों हाथों से। पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवीं पवित्रं कुरु चासनम्। बाएं हाथ में चावल रख करके पृथ्वी का पूजन नमः नमः कहते हुए थोड़ा थोड़ा छत अपने सामने छोड़िएगा। ॐ भूम्यै नमः, ॐ कूर्मासनायै नमः, विमलासनायै नमः, योगासनायै नमः, आधारशक्त्यै नमः, पृथिव्यै नमः, वसुन्धरायै नमः, यज्ञभूम्यै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि। आधारभूता जगतस्त्वमेका महीस्वरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वयैतो दाप्यायते कृष्णमलङ्घवीरे। ॐ भूर्भुवस्वः आधारशक्ति पृथिव्यै नमो नमः। पुनः हस्ते अक्षत पुष्पाणि गृहीत्वा दीपं पूजयेत। हाथ में अक्षत पुष्प लेकर के दीप देवता को नमस्कार करिएगा, पूजन करिएगा। ॐ चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुष प्राणश मुखादग्निरजायत। ॐ भूर्भुवस्वः कर्मसाक्षिणी दीपस्थदेवतायै नमो नमः। ऐसे मुद्राओं से पूजन करिएगा। फिर ॐ लं पृथिव्यात्मकं गन्धं परिकल्पयामि, हम आकाशात्मकं पुष्पं परिकल्पयामि, यं वायव्यात्मकं धूपं परिकल्पयामि, रं तेजसात्मकं दीपं परिकल्पयामि, वं अमृतात्मकं नैवेद्यं परिकल्पयामि, सं सोवात्मकं सर्वोपचारान् राजोपचारान् छत्रचामरं परिकल्पयामि। दीपक की लौ का दर्शन करते हुए हाथ जोड़ के दीप देवता को प्रणाम कर लीजिए। शुभं करोतु कल्याणम् आरोग्यं सुख संपदा मम बुद्धिं प्रकाशं च दीपज्योतिर्नमोऽस्तु ते। भो दीपदेवरूपस्त्वं कर्म साक्षी विघ्नकृत् यावत् कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपस्थ देवतायै नमो नमः। प्रार्थनापूर्वकं नमस्करोमि। फिर हाथ जोड़ के सभी देवी देवताओं को नमस्कार कर लीजिए। आदित्यस्य नमस्कारं कुर्वन्ति दिने दिने जन्मांतर सहस्रेषु दारिद्र्यं नोपजायते। तीक्ष्णदंश महाकाय कल्पान्तो दहनोपमो भैरवाय नमस्तुभ्यं अनुज्ञां दातुमर्हसि। अतुलितबलधामं हेमशैलाभदेहं दनुज बन कृशानुं ज्ञानिनामाग्रगण्यं सकल गुण निधानं वानराणामधीशं रघुपति प्रिय भक्तं वातजातं नमामि। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। गंगा तरंग रमणीय जटाकलापं गौरी निरंतर विभूषित वाम भागं नारायण प्रियमनंग मदापहारं वाराणसी पुरपतिं भज विश्वनाथं। सर्वेभ्यो देवी देवताभ्यो नमो नमः। प्रार्थना पूर्वकम नमस्करोमि। ततः फिर हाथ में अक्षत पुष्प लेकर के भगवान शिव परिवार में जितने भी देवी देवता हैं सभी का ध्यान करिएगा। सर्वप्रथम भगवान गणेश जी का ध्यान करेंगे। हरि ओम मा नमो गणेभ्यो गणपतिभ्यो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यो नमो नमो विरूपेभ्यो विस्वरूपेभ्यो नमो नमः। श्री गणेशाय नमः। ध्यायि ध्यानं समर्पयामि। पुनश्च फिर से हाथ में अक्षत पुष्प लेकर के माँ भगवती उमा जी का ध्यान करिएगा। ओम हरि ओम माँ अम्बे अंबिके अंबालिके नमानयति कश्चन ससस्तिष्वकः शुभद्रिकां काम्पीलवासिनी माँ भगवती अंबिकायै नमो नमः। ध्यायि ध्यानं समर्पयामि। फिर भगवान नंदीश्वर भगवान का ध्यान करेंगे। हरि ही ओम माँ आशो शीशानो वृषभो न भीमो घना घना क्षोभणश्चर्खडीनां शङ्क्रन्दनो निमिख एकवीराः शतग्वंशीना अजयत साकमिन्द्रः। ॐ नन्दीश्वराय नमः। ध्यायि ध्यानं समर्पयामि। भगवान वीरभद्र का ध्यान करेंगे। हरि ओम मा भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्वंशस्तनुभिर्वशेमैः देवैः तं जदायोः। स्वामी वीरभद्राय नमः। ध्यायि ध्यानं समर्पयामि। स्वामी कार्तिक महाराज का ध्यान करेंगे। हरि ओम मा यत्र बाणाः संपतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरादितिः शर्म गच्छतु विश्वाहा शर्म गच्छतु। स्वामी कार्तिकाय नमः। ध्यायि ध्यानं समर्पयामि। भगवान कुबेर का ध्यान करेंगे। हरि ओम मा कुभिदं यवमन्तो यवं चिद्यथा दात्यनुपूर्वं वियूय इहे हैखां कुणुहि भोजनानि ए बर्हिखो नम उक्तिं यजन्ति। कुबेराय नमो नमः। ध्यायि ध्यानं समर्पयामि। भगवान कीर्ति मुख का ध्यान करेंगे। हरि ओम मा ओजश्च मे साहश्च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परुवंखि च मे शरीराणि च म आयुश्च मे जरा च मे जगनेन कल्पन्तां मा। कीर्तिमुखाय नमः। ध्यायि ध्यानं समर्पयामि। भगवान नागराज का ध्यान करिएगा। हरि ओम मा नमोस्तु सर्पेभ्यो जे के च पृथिवीमनु जे अंतरिक्षे जे दिवि तेभ्यः सर्पेभ्यो नमः। ओम नागराजाय नमः। ध्याये ध्यानं समर्पयामि। फिर हाथ में अक्षत पुष्प और बिल्व पत्र लेकर के भगवान श्याम सदाशिव भगवान का ध्यान करिएगा। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्तास्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। पंचवक्त्राय त्रिनेत्राय भगवते सांब सदाशिवाय नमः। ध्याये ध्यानं समर्पयामि। ध्यानान्ते अक्षतपुष्पबिल्वपत्रं समर्पयामि। आगच्छ भगवन् देव यानि चाय स्थिरो भव, यावद् पूजां करिष्यामि तावत् त्वं सुस्थिरो भव। भगवते सांब सदाशिवाय नमः। शिवपरिकर देवताभ्यो नमो नमः। ततः पाद्यादिभिर्संपूजनम्। मन में ओम नमः शिवाय बोलते हुए भगवान का पूजन करेंगे। सर्वप्रथम भगवान के पाद प्रक्षालन करेंगे। चरणों में जल छोड़िएगा, हाथ में जल ले लीजिए। पाद्य के निमित्त सभी लोग जो यहाँ सज्जन वृंद उपस्थित हैं, सभी लोग मन में ओम नमः शिवाय जपते रहिएगा। ओम एतावानस्य महिमातो ज्यायास पुरुषः पादोष विश्वा भूतानि त्रिपादस्यामृतं दिवि। भगवती सांब सदाशिवाय नमो नमः। पाद्योः पाद्यं समर्पयामि। हस्तयोरर्घ्यम्। ॐ शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयशमग्ं सुमना असत। भगवती सांब सदाशिवाय नमो नमः। हस्तयोरर्घ्यं समर्पयामि। अर्घ्यान्ते मुखे आचमनीयम्। ॐ अद्य ओचदधिवक्ता प्रथमो दैव्योऽभिषक अहिंस सर्वाञ्जं भयन्तु सर्वाश जातु धान्यो धराचिः परासुव। मुखे आत्मनीयं जलं समर्पयामि। ततः सर्वाङ्गे स्नानीयम्। ॐ गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। भगवती सांब सदाशिवाय नमः। ततः पंचामृतम आदौ पयस्नानम। भगवान को दूध से स्नान कराइए। हरि ओम मा पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम्। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। ओम शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। भगवती सांब सदाशिवाय नमः। ततः दधिस्नानम्। ओम नमः शिवाय। हरिः ओम मा दधिक्रावणो अकारिखं जिष्णो रसस्वव्याधिनाः सुरभिनो मुखाकरत् प्रण आयुग्ं हितारिखत। भगवती सांब सदा शिवाय नमो नमः। दधिस्नानं समर्पयामि। पयसस्तु समद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यताम्। दधिस्नानान्ते शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। भगवती सांब सदाशिवाय नमः। ततः घृतस्नानम्। हरिः ॐ मा घृतं मिमिक्षे घृतमस्य जोनिरघृते श्रितो घृतं वस्य धाम अनुस्य वधमावहमादयस्व स्वाहा। घृतं ब्रखभिभक्षि हव्यम्। नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यताम्। भगवते शाम्ब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदक्षुद्धात्मनीयं जलं समर्पयामि। ततः मधुस्नानं। हरिः ॐ मा मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवग्वं रजाः मधुद्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुस्नानं समर्पयामि। भगवते शाम्ब सदाशिवाय नमः। मधुस्नानान्ते शुद्धोदक्षुद्धात्मनीयं जलं समर्पयामि। ततः शर्करास्नानं। हरिः ॐ मा अपाग्वं रसमुद्वयसग्वं सूर्ये सन्तग्वं समाहितं मा अपाग्वं रसस्य जो रसस्तमो गृह्णाम्युतमुपयामग्रहीतो सीन्द्राजत्वा दुष्टगृह्णाम्येखति यो निरिन्द्राजत्वा दुष्टतमम्। भगवते शाम्ब सदाशिवाय नमः। शर्करास्नानान्ते शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। ततः मिलितपञ्चामृतम्। हरिः ॐ मा ऊर्क च मे सोऽनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शग्धिश्च मे सपीतिश्च मे क्रथिश्च मे वृष्टिश्च मे जैतरं च म औद्भिद्यं च मे जगनेन कल्पन्ताम्। पञ्चामृतमयानीतं तयोदधिघृतं मधु शर्करा च समायुक्तं स्नानार्थं प्रतिगृह्यताम्। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः सीताः सीताक्षोरुणस्ते रुद्राय पशुपतये कर्णाज्जामा अवलिप्तान् रौद्रान् भोरूपाः पार्जन्याः। भगवते शाम्ब सदाशिवाय नमो नमः। ततः गन्धोदकस्नानं। हरिः ॐ मा गन्धर्वस्त्वा विश्वाभशोः परिदधातु विश्वस्यारिष्टै यजमानस्य परिधीरस्य अग्निरीडीडितः। भगवते शाम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। आपोहिष्ठामयो भुवस्तान ऊर्जे महिरणाय चक्षसे। ततः गन्धोदकस्नानान्ते शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। उद्वर्तस्नानम्। ॐ अग्वं शुनाते अग्वं सोः प्रच्योतां परुखा परोः गन्धस्ते सोममवतु मदाय रसो अच्युताः। भगवते शाम्ब सदाशिवाय नमः। उद्धृतस्नानं समर्पयामि। उद्धृतस्नानान्ते शुद्धोदकशुद्धात्मनीयं जलं समर्पयामि। ततः तीर्थोदकस्नानम्। हरिः ॐ मा जीतीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणाः तीखागुंसहस्रयो जने बधन्वानि तन्मसि। भगवती शाम्ब सदाशिवाय नमो नमः। तीर्थोदकस्नानं समर्पयामि। सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि। भगवती शाम्ब सदाशिवाय नमो नमः। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं मृतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। भगवते शां सदाशिवाय नमो नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि। निर्माल्यम उत्तरे विसृज्य। एक पुष्प भगवान के चरणों से लेकर के पुष्प एक ले लीजिए, अपने आँखों में लगाइए, फिर उसको सूंघ लीजिए, अपने पीछे छोड़ दीजिए। निर्माल्यम उत्तरे विसृज्य हस्तौ प्रक्षाल्यो, फिर हाथ धो लीजिए। पुनः अभिषेकार्थी सर्वोपचारार्थी गंधाक्षतपुष्पं समर्पयामि। धारापात्रं प्रपूजयेत आदौ न्यासम् आचरेयुः। सर्वोपचारार्थी गंधाक्षतपुष्पं समर्पयामि। न्यास करिएगा। हरि ओम। मा मनो ज्योतिर्जुगतामाज्यस्य बृहस्पतिर्जज्ञमिमं तनो त्वरिष्टं जग्नग्वं समिमं दधातु। विश्वे देवा इह मादयन्तामो प्रतिष्ठो हृदयाय नमः। ॐ अबोधिग्निः समिधा जनानां प्रतुधेनुमुवायति मुखासम्मा जह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिस्रतेनापमक्ष शिरसे स्वाहा। ॐ मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं मा कविग्वं सम्राजमदितिं जनानां मासन्ना पात्रं जनयन्त देवाः। ॐ शिखायै वखटो। ॐ मर्माणिते वर्मणाच्छादयामि सोमस्त्वा राजा व्रतेनानुवस्ताम्मा पुरोर्भरीयो वरुणस्ते कृणोतु जयन्तन्तु देवा मदन्तु कवचाय हों। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पातो सम्बाहुभ्यां धमति समपतत्रैर्द्यावा भूमि जनयं देव एकः नेत्रत्रयाय वौषट। ॐ मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वे सुरीरिखः मानो वीरान् रुद्रभामिनो बधिर्हविष्मन्तः सदमित्वा हवामहे। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्तास्तुतिममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवती सां सदाशिवाय नमः। नर्मदेश्वराय नमः। त्रिनेत्राय नमो नमः। ध्यायि ध्यानं समर्पयामि। धारापात्रं पूजयितो अभिषेकम् आरभेतो। थोड़ा ऐसे पहले मुख बंद कर लीजिएगा। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः। शिवाय च शिवतराय च। ॐ हौं जुं शाह ॐ भूर्भुवः स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वः भुवः भूः ॐ शः जुं हौं ॐ ॐ श्री गणेशाय नमः। हरि ओम मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधमा गायत्री त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्सडिहा ककुशोचीभिः शम्यन्तु त्वा द्विपदायाश्चतुष्पदास्त्रिपदायाश्च खट्पदाः विच्छन्दायाश्च षट्छन्दाः शोचीभिः शम्यन्तु त्वा सहस्तोमाः सहच्छन्दस आभृताः सह प्रमारिखयाः सप्तदैव्याः पूर्वे खां पन्थामनुदस्य धीरा अन्वालेभिरे रथ्यो नरसमेन्न। ॐ जज्जाग्रतो दूरमुदैति दैवं तदुषुप्तस्य तथैवैति दूरङ्गमज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो जग्ने कृणवन्ति विदथेषु धीराः यत्पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजाशो यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जीनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृते न सर्वं येन जग्नस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजो ग्रन्थि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्त्वं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिरस्वानिव जन्मनुष्यान्ने नीयते हेतुभिर्वाजिन इव रत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् शभोमिग्वं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदग्वं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो जदन्नेनातिरोहति। एतावानस्य महिमातो जायास्य पुरुषः पादस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदय पुरुषः पादोऽस्येह भवत् पुनः ततो विक्वं विक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः तस्माज्जज्ञा सर्वभूताः संभृतं प्रेखदाज्यं पशोस्तां चक्रे वायव्यानारण्यग्राम्यश्च ये तस्माज्जज्ञा सर्वभूतऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्माद्गजायत तस्मादस्वायजायन्त एके चोभयाद्गतः गावो। तस्माज्जाता अजावयः तं जज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्चै जलपुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमोरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहो राजन्यः कृतः ओरो तदस्य जदवैश्यः पद्भ्यां श्रोत्रम् अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्रावायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षग्वं श्रीस्नोद्योः शमव्रतता पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकाम् अकल्पयन् यत्पुरुषेण हविषा देवा जगयमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इदमः शरद्धविः सप्तास्यासन् परिधयश्रीः सप्तशमिधः कृताः देवा यद्यज्ञं तन्वानाय पुरुषं पशुं जग्नेन जज्ञमयजन्त देवास्थानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्नस्तुर्भुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन् यस्यैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्चते लक्ष्मी च पत्न्या पहोरात्रे पार्श्वेन चत्राणि रूपमस्मिनो व्याप्तं मा ईशन्निखाणां मयिखाणां सर्वलोकं मयिखाणो हरिः ॐ आशुः शिशानो वृषभो न भीमो घनाघनः शोभणसहडीनां शङ्क्रन्दनो निमित एकवीरः शतगुं सेना अजयसाकमेन्द्रः शङ्क्रन्दनेन निमितेन जिष्णुना युधकारेण दुष्यवनेन जिष्णुना तदिन्द्रेण जयतत्साहं युधो नर इकुहस्तेन विष्णुना स इकुहस्तैः सनिकाङ्गेभिर्वासी सग्वं सृष्टा स युध इन्द्रो गणेन सग्वं सृष्टा सोमपाबाहु सर्धिग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जन् सेनाः प्रमृणो जुधा जयन्नस्माकमेध्यभितारथानां बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजैर्। पवित्रमेन्द्ररथमातिष्ठ गोभिद गोत्रभिदं गोभिदं वज्रबाहुं जयन्तमजमप्रमीडान्तमोजसा हिमग्वं सजाता अनुवीरध्वमेन्द्रग्वं सखायो अनुसर्गं राभद्वां अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरेन्द्रः दुष्यवनः पृतनाकाण्डयोऽस्माकं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीना जयन्तीनां मरुतो जन्तुग्राम इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं सदग्राम महामनसां भुवनच्यवानां भोगो देवानां जयतामुदस्तात् उद्धर्खयमघवन्नायुधान् युत्सत्वानां मामकानां मनागुंसि उर्वत्रहन्वाञ्जिनां वाजिनां द्युदथानां जयतां अस्माकमेन्द्रः समृते कुर्वते स्वमाकं इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मां देवा अवताहवेखो अमेखाचितं प्रतिलोभयन्ति गृहाणागान्यवे परेहि अभिप्रेहि निर्दहसुकैरन्धेना मित्रास्तमसा सचन्ताम् अवशिष्टा परापतर्वे ब्रह्मशगुंसिते गच्छामित्रान् प्रपद्य समामीकां कञ्चनोक्षिकः प्रेता जयता नर इन्द्रो वः सर्वजच्छतु उग्रावशन्तु बाहवो न दृश्या तथा शत असौ जासेना मरुतः परे कामभेदिन ओजसा स्पदमाना ताङ्गो हततमसा पर्वतेन दधामि अन्यो अन्यन्न जानन यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु स्वाहा शर्म गच्छतु मर्माणि ते वर्माच्छादयामि सोमराजातेनानुवस्थाम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तो हरिः ॐ ॐ बिभ्राट् बृहद्विपदु सौम्यं मध्वायुर्दधदिग्नपता वविरुतं वातज्योतो अभिरक्षतमना प्रजाः उपकपुरुधा विराजति उदुत्यञ्जातवेदसं देवं वहन्ति केतवः वृषे विश्वाय सूर्यं जेना पावक चक्षसा पुरण्यन्तं जनान् अनुत्वं वरुणस्यसि दैवावधजो आगतग्वं रथेन सूर्यध्वजा मध्वाजग्नग्वं समञ्जाते तं रत्नकायं चित्रं देवानां तं प्रत्नथा पूर्वथा विश्वते मता ज्येष्ठतातिं बर्हिगं सुरविदं प्रचीतेनं व्रजनन्दोहसे धुनिमासं जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्प्रश्निगर्भा ज्योतिर जरायो रजसाभिमाने इममपागं सङ्गमे सोजस्य शिशो न विप्रामतिभिरिहन्ति चित्रं देवानामोदयन्ति। जगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आपराध्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थश्च आन एडाभिर्विधते सुषस्ति विश्वानरः सविता देव एतो अपि दधा जुवानो मत्सखानो विश्वं जगदिभिवे मनीका जगदच्च व्रतहनुदगाभिसूर्य सर्वान्त्रदेन्द्र ते भासे तरण विश्वसतो ज्योतिष्क्रदसि सूर्यः विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्भिवतध्वं सञ्जभार जदेदयुक्तः हरितः सदस्तात्राद्रात्री वासस्तनुते श्रीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं क्रीडुते द्योरूपस्ति अनन्तमन्यदृश्यदस्य पाजः कृष्णमन्यधरितः सम्भरन्ति बणमः असि सूर्यबणादित्यमः अधिमहस्ते शतो महिमा पनस्यते ध्वा देव महा असि वज्रसूर्यस्रवशमः असि सत्रा देव महा असि महन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यम्ब सायन्त इव सूर्यविश्वेदेन्द्रस्य भक्षत वसो निजाते जनमान ओजसा प्रतिभागन्नधिधिम्म अद्या देवा उदिताः सूर्यस्य निरग्वं हसः पिपृता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मृत्यं च हिरण्येन सवितारकेन देव जाति भुवनानि पश्यन् हरिः ॐ हरि ॐ भूर्भुवः स्वः ॐ ॐ नमस्ते रुद्रमन्यव उतो तैकवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकसीः जामि गिरिशन्तहस्ते बिभर्गस्तवे शिवाङ्गिरिव्रतां कुरु माहि पुंसीः पुरुषं जगत शिवेन वचसा त्वा गिरिशाच्च वदामसि यथा नः सर्वमिज्जगदयत्मग्ं सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक अहिश्च सर्वाञ्जं भयं च सर्वाश्च जातु धान्यो धराचीः पराशुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः एचैनगं रुद्रा अभितो चक्षुश्रिताः सहस्रशो वैधागणेन ईमहे असौ जो वसपतिनीलग्रीवो विलोहितः उतैनं गोपा अदर्शन्नदर्शन्नुदहार्जः सदिष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीरुघे अथो अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमभय प्राज्ञोर्व्याम्मा जास्यते हस्तैघवः पराता भगवो वप विजं धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य इकव आभुरस्य निखङ्गधि जाते हेतिर्मे। विष्णुमहस्ते बभूवते धनोः तया स्वान्यविश्वतस्त्वमायक्ष्मायाः परिभुजाः परिते धन्वनो हेतिरस्मान् प्रणितभवाः अथो जयिकुलिष्टवारे अस्मान्निधेहितम् अवतत्यधनुस्तग्वं सहस्राक्षसते कुते निषेजसल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यां मुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उच्छन्तमुतमानमुचितं मानोपधीः पितरं मोदमातरं मानः प्रियास्तन्यो हृदयेरिकः मानस्तोकेतनये मान आयुधिमानो गोघुमानो अश्वेशुरीरिकः मानो वीरा रुद्रभामिनो वधीरयमवन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय तुकीमहे पथीनां पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो बलुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे बालिजाय यौखधीनां पतये नमो नमो मन्त्रिणे बालिजाय कक्षाणां पतये नमो नमो उच्चैर्घोर्घाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्वनां पतये नमो नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिपते तस्कराणां पतये नमो नमः श्रीकायेभ्यो जिघागुंसभ्यो मुष्कतां पतये नमो नमो शिवभ्यो नतञ्चरद्भ्यो पितृङ्कानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वाभ्यशव नमो नम आधन्वानेभ्यः प्रतिदधानेभ्यशव नमो नम आयुच्छभ्यो षड्भ्यश्चव नमो नमो भीषिभ्यो विद्युद्भ्यश्चव नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्चव नमो नमः शयानेभ्यः सीनेभ्यश्चव नमो नमस्तिष्ठभ्यो धावद्भ्यश्चव नमो नमः सभापति सभापतिभ्यश्चव नमो नमो सेभ्यो स्वपतिभ्यश्चव नमो नम आव्याधिनेभ्यो विद्यन्तिभ्यश्चव नमो नम उग्राभिश्चिगुंहतिभ्यश्चव नमो नमो गणेभ्यो गणपतिभ्यश्चव नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्चव नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्चव नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चव नमो नमः। सेनाभ्यः सेनानिभ्यश्चवो नमो नमो रतिभ्यो अरतिभ्यश्चवो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्चवो नमो नमो महभ्यो अर्भकेभ्यश्चवो नमो नमः नमस्कारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मालेभ्यश्चवो नमो नमो निखादेभ्यः पुंसेभ्यश्चवो नमो नमः स्वनिभ्यो मृगयोभ्यश्चवो नमो नमः स्वभ्यः स्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविष्टाय च नमो मीढुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्ध्याय च सवृद्धे च नमो ज्ञाय च प्रथमाय च नम आसवे चाजिराय च नमः सिद्ध्याय च सिद्ध्याय च नम ऊर्म्याय च वसन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलभाय च नमो जघन्याय च बुधन्याय च नमः सौभ्याय च प्रतिसर्जाय च नमो जाम्याय च छेन्याय च नमः शोक्याय च वसान्याय च नमः ऊर्व्याय च कल्याय च नमो वन्याय च कस्याय च नमः स्रवाय च प्रतिस्रवाय च नमः सुखेनाय च सुरथाय च नमः शूराय च वभेदिने च नमो बिल्विने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमिसाय च नमो निखङ्गिणे च बुद्धिमते च नमस्तीक्षणे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कोप्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्याय च नमो वर्ध्याय च वर्ध्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्ज्याय च वार्ज्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थाय च कुल्याय च नमः षष्ठ्याय च फेन्याय च नमः शिखर्याय च प्रवश्याय च नमः विध्वंसिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय प्रपथ्याय च नमः ब्रह्याय। तल्प्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेश्याय च नमः काट्याय च गौरीशाय च नमः सुख्याय च हरिव्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय च लाभ्याय च नमः पूर्व्याय च सूर्याय च नमः पर्णाय च पर्णसाय च नमः उद्गुर्माणाय च भिर्गते च नमः अखिदते च प्रखिदते च नमः इहुग्रभ्यो धनुष्कभ्यश्च वो नमो नमो वाहकीरिकेभ्यो देवानां हृदयेभ्यो नमो विचिन्वद्भ्यो नमो विक्षिणद्भ्यो नमः अनिर्हतेभ्यः प्रापे अन्धशर्वते दरिद्रनीललोहितौ आशां प्रजानां मेकां पशूनां हेमारोङ्गमोचनः किञ्चना ममतो इमा रुद्राय तवसे कपर्दिने क्षयवीराय प्रवरामहे मदीः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरम् धाते रुद्रशिवा तनो शिवा शिवा विश्वाहा भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसि परिणोरुतस्य हेतुर्वृणक्तु परिस्तेतस्य दुरमतिरघायोः अवस्थिरामघवद्भ्यस्तनुस्वमीढुस्तोकायतनयाय मृड मेढुष्टमशिवतम शिवनः सुमना भव परमे भ्रक्ष आयुधन्निधाय कृतिं वशान आचरपिनाकं बिभ्रदागहि विक्रीरविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहवेस्तव हेतयः तासामीशानो भगवः पराचीना मुखाग्रधि असङ्ख्याता सहस्राणि ते रुद्रा अधिभूम्यां तेषां सहस्रयोजनेव धन्वानि तन्मसि अस्मिन्नः तर्णवेन्तरिक्षे भवा अधि तेषां सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः श्रुतिकण्ठादिवगुं रुद्रा उपसृताः तेषां सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः श्रुतिकण्ठाः सर्वा अधक्षमाचराः तेषां सहस्रयोजनेव धन्वानि तन्मसि ते वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः तेषां सहस्रयोजनेव धन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषां सहस्रयोजनेव धन्वानि तन्मसि ये पथां पथिरक्षयैरवरा आयुर्युधाः तेषां सहस्रयोजनेव धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति शिखाहस्तानि खण्डिनाः तेषां सहस्रयोजनेव धन्वानि तन्मसि येनेषु विभजन्ति पात्रे कुपिबतो जनान् तेषां सहस्रयोजनेव धन्वानि तन्मसि एतावन्तश्च भूयागुंसश्च दिशो रुद्राभितस्थिरे तेषां सहस्रयोजनेव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवे खां वर्खमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीर्दशोर्ध्वाः तेभ्यो। तेभ्यो नमो अस्तु तेनो भवन्तु तेनो मृडयन्तु ते जन्तुक्माजश्च नो वैष्टितमेकाञ्जं वेदमः नमो दुर्गेभ्यो जे अन्तरिक्षे जे खाम्भात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो भवन्तु तेनो मृडयन्तु ते जन्तुक्माजश्च नो वैजितमेकाञ्जं वेदमः नमो दुर्गेभ्यो जे प्रतिज्ञां जे खाम्बन्धमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीची दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो भवन्तु तेनो मृडयन्तु ते जन्तुक्माजश्च नो द्वैजितमेघां जयन्ति। ॐ स्वः भुवः भूः ॐ ॐ हरिः ॐ मा वयगं सोमव्रते भवनस्तनो बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुवस स्वाहैकते रुद्रभाग आखुस्ते पसः अवरुद्रमदे मयजवदेवं त्रयम्बकं यथा नो वशशरद्यथानः श्रेयसरद्यथानो व्यवसाययातो भेखजमसि भेखजङ्गवे स्वाय पुरुषाय भेखजं मा सुखं मेधाय मेष्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनामृतो मुक्षीयमानुतः एतते रुद्रा वसन्ति न परो मूजवतोतिः अवतत धन्वा पिनाकावसः प्रतिवासा अहिगंसन्नः शिवोतिः प्रायुखं जमदग्नेः कश्यपस्य त्रायुखं जदेवे कुत्रायुखं तन्नो अस्तु त्रायुखं शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि वंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय स्वप्रजास्ताय सुवीर्याय हरिः ॐ मा ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासहवाश्च बीजुगुवा च विक्षिपः स्वाहा अग्नित्वं हृदयेनाशनित्वं हृदयाग्रेण पशुपतिं कृष्ण हृदयेन भवं जगना सर्वं मत्सनाभ्यामीशानं मन्युना महादेवमन्तः परसवीनो ग्रन्देवं वनिष्ठुना वसिष्ठहनोः सिंहेन कोशाभ्याम् उग्रं लोहितेन विद्रगुं सव्रतेन रुद्रव्रतेनेन्द्रं प्रकीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यं रुद्रस्यान्तः पार्श्वव्यं महादेवस्य जगृच्छर्वस्य वनिष्ठोः पशुपतेः पुरीतः हरिः ॐ। ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे भीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जगनेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे स्वश्च मे चित्तं च मे आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं। होत्रं च मे दक्षश्च मे बलं च मे यज्ञेन बलवन्तां मा ओजश्च मे साहश्च म आत्मा च मे तनोश्च मे वर्म च मे अङ्गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च म आयुश्च मे जरा च मे जग्नेन कलवान्तां मा ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरिमा च मे द्राविमा च मे वृधं च मे वृधिश्च मे जग्नेन कलवान्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिम्यमाणं च मे सुकृतं च मे सुकृतं च मे जग्नेन कल्पन्तां ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुर्वं च मे ददनं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जग्नेन कलवान्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे गात्रं च मे सोश्च मे प्रसोश्च मे शीलं च मे लयश्च मे जग्नेन कलवान्तां शयं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयसश्च मे वशीयश्च मे रसश्च मे जग्नेन कलवान्तां ऊर्ज च मे शोणिता च मे पयश्च मे रसश्च मे ऋतं च मे मधु च मे सदिश्च मे सपीतिश्च मे रसिश्च मे वृष्टिश्च मे जयं च मे औधर्यं च मे जग्नेन कलवान्तां रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे चक्षुश्च मे जग्नेन कलवान्तां भीतं च मे वीर्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपद्यं च मे ऋधं च मे ऋषिश्च मे विघ्नं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे जग्नेन कलवान्तां बृहश्च मे जवाश्च मे माताश्च मे तिलाश्च मे मृगाश्च मे खल्वाश्च मे प्रियं मे रावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च जग्नेन कलवान्तां असमा च मे मृतिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे प्रभु च मे जग्नेन कलवान्तां अग्निश्च म आपश्च मे विरुधश्च मे ओषधयश्च मे कृष्णभुजाश्च मे कृष्णभुजाश्च मे ग्राम्याश्च मे पशवारयाश्च मे भृतं च मे भृतिश्च मे भूतं च मे भूतिश्च मे जग्नेन कलवान्तां वसु च मे वसुतिश्च मे धर्म च मे शक्तिश्च मे अर्थश्च मे मश्च म इतिहाश्च मे गतिश्च मे जग्नेन कलवान्तां अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जग्नेन कलवान्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जग्नेन कलवान्तां। पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जगनेन गलवन्तम् अगुंसश्च मे रश्मिश्च मे नाभिश्च मे धिपतिश्च मे उपागुंसश्च मे अन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च मे जगनेन गलवन्तम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुतुतेजाश्च मे निष्कलयश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जगनेन गलवन्तम् श्रुतश्च मे सदसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे रामाणश्च मे विघवणे च मे पूतभृच्च म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे ववृतश्च मे स्वगाकारश्च मे जगनेन गलवन्तम् अग्निश्च मे धर्मश्च मे धश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे कुलयः शर्करयो दिशश्च मे जगनेन गलवन्तम् वृतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रि ऊर्वशी मे हरिहरथन्तरी च मे जगनेन गलवन्तम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जगनेन कल्पन्ताम् चतस्रश्च मे स्तौ च मे स्तौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जगनेन गलवन्तम् त्रयवि च मे त्रयवि च मे दिव्यवाच च मे दिव्यौहि च मे पञ्चावि च मे पञ्चावि च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्यवाच च मे तुर्यौहि च मे जगनेन गलवन्तम् पशुवाच मे पशवहि च म उक्षाश्च मे वशाश्च ऋषभश्च मे देहश्च मे नर्वाश्च मे धेनुश्च मे जगनेन गलवन्तम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा अर्पतये स्वाहा नेमुकाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्याय स्वाहान्त्याय भौनाय स्वाहा भुवनपतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा ईरन्ते राळविराजन्तदिजमन ऊर्जे। त्वा भ्रष्टै त्वा प्रजानां त्वाधिपत्याय आयुर्जग्नेन कलवतां प्राणो जग्नेन कलवतां चक्षुर्जग्नेन कलवतां श्रोत्रं जग्नेन कलवतां वाजग्नेन कलवतां मनो जग्नेन कलवतां आत्मा जग्नेन कलवतां ब्रह्म जग्नेन कलवतां ज्योतिर्जग्नेन कलवतां सर्जग्नेन कल्पतां पृष्ठं जग्नेन कलवतां जग्नो जग्नेन कलवतां यस्तोमशयजुश्चरिकसा ब्रविहरन्तरन्तरं च सदेर्वा अग्नामृता अभूम प्रजापतेः प्रजापभूम वेद स्वाहा। हरिः ॐ ऋचं वाचं प्रपदे मनो जजुः प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहौधो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वादिनेहं बृहद्वदिनमेतदधातु तन्नो भवतु भुवनस्य पतिः। भूर्भुवः स्वः। कया नश्चित आभुवदोति सदा वृधः सखा कया सचिष्टया वृता कया सव्यो मदानमग्निष्ठो मत्सदं दशः दृढाचिदारुजे वसुः अभिगुणः सखेनामभिता झरिणां सतं भवासूतिभिः कया त्वन्यऊत्याभिप्रमन्दसे वृखन् कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवतु शमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुरुमः सन्नो वातपवताग्वं सन्न तपतु सूर्यः सन्न गजक्रनिकृदेवाः पर्जन्यो अभिवर्गतु आहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्निभवभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्राभूषणा वाजसातौ शमिन्द्रा सोमा सुविताय संयोः सन्नो देवीरभिस्तयापो भवन्तु भीतये संयोरभिस्रवन्तु नः स्योना पृथिविनो भवान्यक्षरा निवेशनि यच्छानः सर्वसमृद्धाः आपो हिष्ठामयो भुवस्तानौर्जी दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्य वषतीरिव मातरः तस्मा अरङ्गमामो यस्य छयायनवद्यत आपो जनयथा जनः द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि मित्रस्य मा चक्षुषा सर्वाणि भूतानि समिञ्जन्तां मित्रस्य चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे हृदे हमा ज्योते सन्दसि व्यास ज्योते सन्दसि व्याशम्ब नमस्ते हरसे शोचिके नमस्ते अस्वचिके अन्यास्ते अस्मन्तपन्तु हेतयः पावको अस्मभ्यः त्वं शिवो भव नमस्ते अस्तु विद्वते नमस्ते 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 भगवन्नस्तु समे हसि हसि जतो यतः समीहसे ततो नो अभयं गुरु शन्नः गुरुप्रजाभ्यो भयन्नः प्रजोभ्यः सुमित्रियान्। वयं चक्षुरेव बहिरं पुरस्तात् शुक्रमुच्चरत पश्येम शरदा शतं जीवेम शरदा शतं शृणुयाम शरदा शतं ब्रवाम शरदा शतमधीनाः श्याम शरदा शतं भूयश्च शरदा सदा। हरिः ॐ मा ॐ स्वस्ति न इन्द्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पय ओषधीषु पयो दिव्यान्तरिक्षे पयोधाः पयस्वतीः प्रदिशा सन्तु मह्यम्। ॐ विष्णोरराजमसि विष्णोः सप्तेशो विष्णोः शिवरसि विष्णो ध्रुवो शिवमसि विष्णवे त्वा। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो खघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा। ॐ शिवो नामाशिवधितिस्ते पिता नमस्ते अस्तु मामाहि वंशे निवर्तयाम्यायुधेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्वाय सुवीर्याय। ॐ विश्वानि देव सवितदुरिता निपराशुव यद्भद्रा तन्न आसुव। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे कामवादिकवेदानां रसो यत्सामसर्वेकामेवैन तद्वेदानां रसेनाभिषिञ्चति। शान्तिः शान्तिर्भवतु। सर्वारिष्ट शान्तिर्भवतु। अस्तु अमृताभिषेकोऽस्तु। अस्तु अमृताभिषेकः। फिर से न्यास करिएगा। हरि ॐ मनोज्योतिर्जगदामाजस बृहस्पति जगन्मिमन्तनो त्वरितं जग्नग्वं समिमं ददातु पृथिवी देवाश इह मादयन्तामो प्रतिष्ठ हृदयाय नमः। ॐ अवजनिग्वं समिधा जनानां प्रदुधेनुमिव यति मुखा सम्मा जवा इव प्रवयामुज्जिहाना प्रभानवः शिशते नाकमक्ष शिरसि स्वाहा। ॐ मूर्धानन्दिव हरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविग्वं सम्राजमतिथिञ्जानानामाशन्न पात्रं जनयन्तु देवाः शिखायैव घट। ॐ वर्माणि ते वर्मणा छादयामि सोमस्वा राजामृतेनानुवस्तां उरोरवरी वरुणते कृणोतु जयन्तं त्वानु देवा मदन्तो कवचाय हुम्। ॐ विश्वत चक्षुरुद विश्वत मुख विश्वत बाहुरुद विश्वत वात धं बाहुध्यां धं सम्पतत्रैत्या वा भूमि जनयन् देव एकः नेतत्राय औखट। ॐ मानस्तोके तनये मान आयुखिमानो वैघुमानो अक्षयपुरीरिखः मानो वीरा रुद्रभामिनो बधिरभिगुमन्तः सदमिद्वा हवामहे अस्त्राय पट। गंगातरंगरमणीय जटाकलापं गौरी निरंतर विभूषित वामभागं नारायण प्रियमनंगमदापहारं वाराणसी पुरपते भज विश्वनाथम्। भगवते सांब सदा शिवाय नमो नमः। हस्ते जलमादाय अनेन कृतेन रुद्राभिषेकाख्यकर्मणा श्री भवानी शंकर महारुद्रः प्रियन्तान् मम सांब सदा शिवार्पणमस्तु। अस्तु सांब सदा शिवार्पणम्। ततः शुद्धोदक स्नानम्। ॐ शुद्धवालाः सर्वशुद्धवालो मणिवालतदाश्विनाः श्वेताः श्वेताक्षरुणस्ते रुद्राय पशुपतये कणाजाम अवलिता रुद्रानभोरूपा पाजन्याः। भगवते सांब सदा शिवाय नमो नमः। ॐ हरि पदाम्बुजा नर्मदा महे सरयो चन्द्रभागाभ्ययावृतं जलजवासितां स्नानहेतवे जनापे गृह्यताम् अर्पितं जलं जनापे गृह्यताम् अर्पितं जलं। भगवते शाम्ब सदा शिवाय नमो नमः। गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयो महेन्द्रतनया चर्मण्वती वेदिका क्षिप्रा। भगवते शाम्ब सदाशिवाय नमो नमः। शुद्धोदक शुद्धवस्त्रेण मूर्तिं सम्यक् सम्प्रोक्ष्य किञ्चित् गन्धानुलेपनपूर्वकं मूर्तिं पीठोपरि संस्थाप्य ततः पूजनं भगवते साम्ब सदाशिवाय नमो नमः। भगवते साम्ब सदाशिवाय नमः इत्रलेपनम्। ॐ अग्ं शुनाते अग्ं सोः प्रचितां परुखा परोः गन्धस्ते सोममवतु मदाय रसो अच्युताः त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात्। भगवते शाम्ब सदाशिवाय नमः। ततः वस्त्रोपवस्त्रम्। ॐ सुजातो ज्योतिखा सहस्रमवरुधमा सदस्वः वाशो अग्ने विश्वरूपद्वं संवयस्य विभावसोः शीतवातोष्णसन्त्राणं लज्जाया रक्षणं परं देहालङ्करणं वस्त्रम् अतः शान्तिं प्रयच्छ मे। भगवते साम्ब सदाशिवाय नमः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। भगवते साम्ब सदाशिवाय नमः। ॐ नमः शिवाय। अथ यज्ञोपवीतम्। यज्ञोपवीतं परमं पवित्रं प्रजापतिर्या सहजं पुरस्तात् आयुष्यमग्रं प्रतिमोञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतमुपनह्यामि। भगवते साम्ब सदाशिवाय नमः। यज्ञोपवीतान्ते आत्मनीयं जलं समर्पयामि। ततः गन्धं विलेपयामि। ॐ त्वां गन्धर्वा अघनस्त्वामिन्द्रस्त्वामप्रहवतिः त्वामोषधि सोमो राजा विद्वान् क्षमादमुच्यतो। गन्धं विलेपयामि। भगवते साम्ब सदाशिवाय नमः। भस्मं प्रसद्य भस्मनायोनिमपश्च पृथिवीं मग्ने सग्वं सृज्यमात्रभिस्तं ज्योतिष्मान् पुनरा सदाः। भस्मं विलेपयामि। भगवते साम्ब सदाशिवाय नमः। ततः कुङ्कुमं विलेपयामि। कुङ्कुमं कामनादिव्यं कामनाकामसम्भवं कुङ्कुमेनार्चितो देव पूज्यतां परमेश्वरः। भगवते साम्ब सदाशिवाय नमः। कुङ्कुमं विलेपयामि। अक्षतान्। ॐ अक्षन्न मे मदन्तह्यवप्रिया अधोखत अस्तोखतस्य भानव विप्राणविष्टय मतिजो जान्वेन्द्रते हरे। अक्षतान् समर्पयामि। भगवते साम्ब सदाशिवाय नमः। पुष्पं पुष्पमालां तरुणमल्लिका कुन्दमालते बकुलपङ्कजा नाम समुच्चये सतत सोत्रिता भक्तितो माया जनपे गृहता पुष्पहार अर्पितं जनपे गृहता पुष्पहार। साम्ब सदा शिवाय नमः। काण्डात् काण्डात् परोहन्ति परुखः परुखस्परि एवानो दोर्भे प्रतनो सहस्रेण शतेन जा। दूर्वाङ्कुरान् समर्पयामि। बिल्वपत्रं मा ॐ नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुधिने च नमः। श्रुताय च श्रुतसेनाय च नमो धनुर्याय च हनन्याय च। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिनायुधं त्रिजन्म पापसंहारं बिल्वपत्रं शिवार्पणम्। भगवान भोलेनाथ पर बिल्वपत्र उल्टा चढ़ाइए, जिधर राम नाम लिखा है भगवान शंकर जी के सर पर ऐसे, हाँ उल्टा ऐसे ऐसे। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुधं त्रिजन्म पापसंहारं बिल्वपत्रं शिवार्पणम्। काशीवासनिवासी च कालभैरवदर्शनं कोटिकन्या महादानं बिल्वपत्रं शिवार्पणम्। त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि बिल्वपत्रं शिवार्पणम्। अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो बिल्वपत्रं शिवार्पणम्। शालिग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं बिल्वपत्रं शिवार्पणम्। दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानं बिल्वपत्रं शिवार्पणम्। लक्ष्म्यास्तन उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि बिल्वपत्रं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय बिल्वपत्रं शिवार्पणम्। भगवते शाम्ब सदा शिवाय नमः। बिल्वपत्राणि समर्पयामि। ततः नाना परिमलद्रव्याणि ॐ अहिरिव भोगैः परजेति बाहुञ्जाया हेतिं परिवाधमानः हस्तगणा विश्वा वयुनानि विद्वान् पुमान् पुमाग्वं सम्परिपातु विद्वदः विद्यन्धनः कपर्दिनो विशल्यो बाणवा उत अनेशनस्य जा इखव आभुरस्य निखङ्गधिः अबीरं च गुलालं च चोवा चन्दनमेव च अवीरेणार्चितो देव पूज्यतां परमेश्वरः। अबीरं गुलालं नाना परिमलद्रव्यं समर्पयामि भगवते शाम्ब सदा शिवाय नमो नमः। अशितिगिरिशमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखने पत्रमुरवे लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति। भगवते शाम्ब सदा शिवाय नमः। हस्ते गन्धपात्रं गृहीत्वा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। बाएं हाथ में चंदन का पात्र रख लीजिए। भगवान शंकर जी के अंगों का पूजन, थोड़ा थोड़ा चंदन छिड़क करके ऐसे ओम पूजयामि पूजयामि। ॐ ईशानाय नमः पादौ पूजयामि। ॐ शंकराय नमः जंघे पूजयामि। ॐ शिवाय नमः जानुनी पूजयामि। ॐ शूलपाणये नमः। गुल्फौ पूजयामि। ॐ संभवे नमः। कटिं पूजयामि। ॐ स्वयंभुवे नमः। गुह्यं पूजयामि। ॐ महादेवाय नमः। नाभिं पूजयामि। ॐ विश्वकर्त्रे नमः। उदरं पूजयामि। ॐ सर्वतोमुखाय नमः। पार्श्वे पूजयामि। ॐ स्थाणवे नमः। स्तनौ पूजयामि। ॐ नीलकण्ठाय नमः। कण्ठं पूजयामि। ॐ शिवात्मने नमः। मुखं पूजयामि। ॐ त्रिनेत्राय नमः। नेत्रे पूजयामि। ॐ नागभूषणाय नमः। शिरं पूजयामि। ॐ देवाधिदेवाय नमः। सर्वाङ्गं पूजयामि। अभीष्टसिद्धिं मे देहि शरणागतवत्सल भक्त्या समर्पये तुभ्यं समस्तावरणार्चनं। समस्तावरण देवी देवताभ्यो नमो नमः। गन्धं पुष्पं विलेपयामि भगवते शाम्ब सदा शिवाय नमः। ततः धूपं दीपमाघ्रापयामि। ॐ वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धवोत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। साज्यं च वर्तिसंयुक्तं वह्निनायोजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापहम्। हस्तौ प्रक्षाल्यो पुरतः नैवेद्यं संस्थाप्यो। ॐ नाभ्यायासीदन्तरिक्षगुं विष्णोर्जोः समवर्तत पद्भ्यां भूम्यदिशः श्रोत्रा तथा लोकान् अकल्पयन्। प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये आत्मनीयं जलं समर्पयामि। एक आचमनी जल छोड़ दीजिए। पुनरपि ध्यानम, फिर से ध्यान करिएगा। भगवान प्रसाद ग्रहण कर रहे हैं। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। फिर 3 बार आचमनी से जल छोड़ दीजिए। पूर्वापोषणम उत्तरापोषणम हस्तमुख प्रक्षालनं समर्पयामि। करोद्वर्तनार्थे चंदनं पुष्पं समर्पयामि। सिञ्चन्ति परिसिञ्चन्ति सिञ्चन्ति सिञ्चन्ति पुनन्ति चासुरायैव भ्रेकिन्तो वदति किन्त्वाह। अग्वंशुनाति अग्वंशुः प्रजतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युताः। भगवते शाम्ब सदा शिवाय नमः। ऋतुफलम् ॐ जाः फलनिर्जाय फलाय बद्वाजाय बद्वणिः बृहस्पति प्रसोतास्तानो मञ्चन्त गुंहसाः। ऋतुफलं निवेदयामि। इदं फलं मया देवा स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवेत् जन्मनि जन्मनि। ऋतुफलं समर्पयामि। ऋतुफलान्ते मुखवासार्थे सफलताम्बूल एलालवङ्गादिकं समर्पयामि। पूगे फलं महद्दिव्यं नागवल्लीदलयुतं हेलादिचूर्यसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। भगवते साम्ब सदा शिवाय नमः। न्यूनातिदोषपरिहारार्थे साधुगुण्यार्थे द्रव्यदक्षिणां निवेदयामि। हिरण्यगर्भाः समवर्तताग्रे भूतस्य जाताः पतिरेकयासीत सदाधार पृथिवीं व्यामुते माङ्गस्मै देवाय हविखा विधेम। भगवते साम्ब सदा शिवाय नमो नमः। सभी लोग हाथ जोड़ करके भगवान शंकर जी से प्रार्थना करिएगा। ओम। जटाटवी गलज्ज्वलप्रवाहभावितस्थले गलेवलम्बलम्बिताम्बुजङ्गतुङ्गमालिका डमड्डमड्डमड्डमन्निनादमड्डमर्वयं चकार चन्द्रताण्डवं तनोतु नः शिवः शिवं जटाकटाह सभ्रम भ्रमन्निलिम्प निर्झरि विलोलबेच वल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्ट पावक किशोर चन्द्रशेखरे रते प्रदक्षिणं मम धराधरेन्द्र नन्दिनी विलासबन्धु बन्धुरत् पुरद्रगन्ध सन्तते प्रमोदमान मानसि कृपाकटाक्ष धोरणी निरुद्ध दुर्धरापदे क्वचिद्दिगम्बरे मनो विनोद मे तु वस्तुनि जटाभुजङ्ग पुङ्गलस्फुरस्फणामणिप्रभा कदम्ब कुङ्कुमद्रव प्रलिप्त दिग्वधूमुखी मदान्धसिन्धुरसफुरत्वगुत्तरीय मे दुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरि सहस्रलोचन प्रभृत्य शेखलेखशेखरः सोनिधोलधोरणे विधोसराङ्घ्रिपीठभू भुजङ्गराजमालया निबद्धजाट जोटका श्रियैचिराय जायतां चकोरबन्धुशेखरः ललाट चत्वरज्ज्वलद्धनञ्जय लिङ्गभानिपेत पञ्चसायकं नमन्निलिम्पनायकं सुधामयोखलेखया विराजमानशेखरं महाकपाल सम्पदे शिरोजटालमस्तु नः करालबालपट्टिका धगद्धगद्धगज्ज्वलद्धनञ्जयाहुति कृत प्रचण्ड पञ्चसायकी धराधरेन्द्र नन्दन कुचाग्रचित्रपत्रक प्रकल्पनैकशिल्पने त्रिलोचने रतिर्मम नवीन मेघमण्डली निरुद्ध धरस्फुहर निशेतने तमः प्रबन्धबद्ध कन्दरः निलिम्प निर्झरी धरस्तनोतु कृत्य सिन्धुरः कलानिधान बन्धुरा श्रियं जगद्दुरन्धरः प्रफुल्ल नील पङ्कज प्रपञ्च कालिम प्रभा बलिम्ब कण्ठ कण्डले रुचि प्रबन्ध कन्धरम् छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजाच्छिदान्धकच्छिदं तमन्तकच्छिदं भजे अखर्व सर्वमङ्गला कला कदम्ब मञ्जरे रसप्रवाह माधुरे मृदुव्रतं स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे जयत्पदभ्र भ्रमद्भुजङ्गमश्वसद्विनिर्गमद्गमत्पुरकरालभालभ्यबाढ्यमिन्धिमिन्धिमिन्ध्वनामृदङ्गत्वङ्गमङ्गलं वनक्रम प्रवर्तित प्रचण्ड ताण्डवः शिवः दृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्रजो गरिष्ठलक्षलोक्षयो पक्ष पक्षयो तृणारबिन्दु चक्षुषो प्रजामही महेन्द्रयो समं प्रवर्तिकः कदा यदा शिवं भजाम्यहं कदा निलिम्प निर्झरी निकुञ्ज कोटरे वसन् विमुक्त दुर्मति सराशिरास्तमञ्जलिं वहन् विलोले लोले लोचनो राम भाले लग्न का शिरेत मन्त्रमोच्चरन् कदा सुखे भवाम्यहं इमं हि नित्यमेव मुक्तमोत्तमस्तमस्तवं पठश्रवन् ब्रुवन्नर विशुद्धमेति सन्ततं हरे गुरौ सुभक्तिमासु याति नान्यथा गतिं विमोहनं विदेहिनां सुसङ्गरस्य चिन्तनं विमोहनं विदेहिनां सुसङ्गरस्य चिन्तनं पूजावसान समये दशवक्त्रगीतं यः शम्भुपूजन परं पठति प्रदोषि तस्य स्थिरां हृदगजेन्द्रतुरङ्गयुगुतां लक्ष्मी सदैव सुमुखे प्रददाति शम्भो। सौराष्ट्रे सोमनाथं चाश्रीशैले मल्लिकार्जुनम्। उज्जैन्यां महाकालम् ओङ्कारम् अमरेश्वरम् परल्यां वैद्यनाथं च डाकिन्याभिशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां च विश्वेशं त्र्यम्बकं गोमते तटे हिमालये तु केदारं घोषवेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पर्ये नरा शब्दजन्म कृतं पापं स्मरणेन विनश्यति। पापोऽहं पापकर्माहं पापात्मा पापसम्भवात् त्राहि मां पार्वतीनाथ सर्वपापो हरो भव सर्वकष्टहरो भव। मृत्युञ्जय महादेव त्राहि मां शरणागतिं जन्म मृत्यु जरा व्याधि पीडितै कर्म बन्धने। भगवते सदा शिवाय नमः। प्रार्थना पूर्वकं नमस्करोमि। Hello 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 hello. चंद्रमा ॐ चंद्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रादायुष प्राणश मुखादग्निरजायत इदग्ं हविः प्रजननं मे अस्तु दशवीरग्ं सर्वगणग्ं स्वस्तये आत्मशनि प्रजासनि पशुशनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्माशु धत्तो आरार्त्रिपार्थिवग्ं राजाः पितुरपरायिधामभिः दिवाः सदा गुंसिप्रहति वितिष्ठ स आत्वे खं वर्तते तमः। ह्रीं इति प्रज्वाले नमः इति सम्पूज्य ज्वालामालिन्यै नमः। आरार्तिक्यम् आरती उमा रमण की जय सरोज मकरंद को पी जय आरती उमा रमण की जय मुख सरोज मकरंद को पी जय कुंद इंदु सम श्वेत कमल सम शंख कंठ जिमि मुख कीली जय कुंद इंदु सम श्वेत कमल सम शंख कंठ जिमि मुख कीली। रज तम त्रिभुवन की जय। गंग ललाट प्याल और सोहे शतरज तम त्रिभुवन की जय। आरती उमा रमण की जय। मुख सरोज मकरंद को जय। आरती उमा रमण की जय। मुख सरोज मकरंद को जय। रक्त नवन राजीव नयन को नयनन में नयन कर ली जय। रक्त नवल राजीव नयन को नयनन में नयनन कर ली जय। श्वेत कमल से उर अधरन की दिव्य नासिका की कर ली जय। श्वेत कमल से उर अधरन की दिव्य नासिका की कर ली जय। आरती उमा रमण की जय। मुख सरोज मकरंद को जय। आरती उमा रमण की जय। मुख सरोज मकरंद को जय। कथा सुधावट तरुतर करके उमा श्रवण पुट तृप्त करत है। कथा सुधावट तरुतर करके उमा श्रवण पुट तृप्त करत है। देखी राम पर भक्ति उमा की अर्ध नारी नर रूप धरत है। देखी राम पर भक्ति उमा की अर्ध नारी नर रूप धरत है। उमा शिवा शिव प्राण की जय। जन्म सुफल अपनो कर जय। उमा शिवा शिव प्राण की जय। जन्म सुफल अपनो कर जय। आरती उमा रमण की जय। मुख सरोज मकरंद को जय। आरती उमा रमण की जय। मुख सरोज मकरंद को जय। शिव नायक सुत के प्राण की किंकर के प्रभु की कर ली जय। शिव नायक सुत के प्राणन की किंकर के प्रभु की कर ली जय। राम भक्ति और कथा सुधा सुन भक्ति मुक्ति को फल कर ली जय। राम भक्ति और कथा सुधा सुन भक्ति मुक्ति को फल कर ली जय। आरती उमा रमण की जय। मुख सरोज मकरंद की जय। आरती उमा रमण की जय। मुख सरोज मकरंद को जय। कुंद इंदु सम श्वेत कमल सम शंख कंठ जिमि मुख की जय। कुंद इंदु सम श्वेत कमल सम शंख कंठ जिमि मुख की जय। गंग ललाट व्याल उर सोहे सत। सतरज तम त्रिभुवन की जय। गंग ललाट प्याल उर सोहे सतरज तम त्रिभुवन की जय। आरती उमा रमण की जय। मुख सरोज मकरंद को की जय। आरती उमा रमण की जय। मुख सरोज मकरंद को की जय। आरती उमा रमण की जय। मुख सरोज मकरंद को की जय। कर्पूर गौरम करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। जलेन शीतलीकरणं पुष्पैः देवाभिवन्दनं देववन्दनं सचक्षुर्वन्दनम् आत्मकल्याणार्थाय आत्माभिवन्दनं हस्तौ प्रक्षाल्य हस्ते मन्त्रपुष्पाञ्जलिना ध्यायेतो। हरिः ॐ जगनेन जगन्मयजं तदेवास्तानि धर्माणि प्रथमान्य शन्नो तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। हरिः ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। हरिः ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्यं राज्यं महाराज्यमाधिपत्य समन्तपर्यायै स्यात् सार्वभौमः सार्वायुखयान्तादात्परार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराडिति तदपि सश्लोकोऽभिहितो मरुतः परिवेष्टारो मरुतस्यावशनग्रहे आवीक्षितस्य कामपरे विश्वे देवा सभासद इति। हरिः ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतसपात शम्बाहुभ्यां भमति समपतत्रैर्द्या वा भूमि जनयन् देव एकः। हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। हरिः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरिः ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरिः ॐ आञ्जनेयाय विद्महे पवनपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। हरिः ॐ कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो दुर्गा प्रचोदयात्। हरिः ओं शिवपुत्राय विद्महे रामभक्ताय धीमहि तन्नो गुरुः प्रचोदयात्। हरिः ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। सेवन्तिकाबकुलचम्पकपाटलाभ्रै पुन्नागजातिकरवीररसालपुष्पै बिल्वा प्रवालतुलसीदलमञ्जरीभिः त्वां पूजयामि शिवशङ्कर मे प्रसीद। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तो गृहाण परमेश्वरः। भगवती शाम्ब सदा शिवाय नमः। चरणकमलयोः मन्त्रपुष्पाञ्जलिं समर्पयामि। बोलिए गणपति गजानन महाराज की जय, सीतारामचंद्र भगवान की जय, उमापति महादेव की जय, वृंदावन बिहारी लाल की जय, सद्गुरुदेव भगवान की जय, गंगा मैया की जय, आज के आनंद की जय, धर्म की जय हो, धर्म की जय हो, अधर्म का नाश हो, अधर्म का नाश हो, प्राणियों में सद्भावना हो, प्राणियों में सद्भावना हो, विश्व का कल्याण हो, विश्व का कल्याण हो, सत्य सनातन धर्म की जय हो, सत्य सनातन धर्म की जय हो, गौ माता की जय हो, गौ माता की जय हो। नमः पार्वती पतये हर हर महादेव शंभो। नमः सर्वहितार्थाय जगदाधार हेतवे साष्टांगोऽयं प्रणामस्ति प्रयत्नेन मया कृतः। मेरा नाम उदित पांडे है, मैं दिल्ली से बिलोंग करता हूँ। आज मैं गुरुजी के लिए एक भजन प्रस्तुत कर रहा हूँ। सारे तीर्थ धाम आपके चरणों में, हे गुरुदेव प्रणाम आपके चरणों में। सारे तीर्थ धाम आपके चरणों में, हे गुरुदेव प्रणाम आपके चरणों में। सारे तीर्थ धाम आपके चरणों में, हे गुरुदेव प्रणाम आपके चरणों में। गुरु हृदय माँ गौरी लक्ष्मी, कंठ शारदा माँ का है। गुरु हृदय माँ गौरी लक्ष्मी, कंठ शारदा माँ का है। जो भी मुख से वचन कहे वो वचन सिद्ध हो जाता है, वचन सिद्ध हो जाता है। है गुरु ब्रह्मा है गुरु विष्णु, है शंकर भगवान आपके चरणों में। हे गुरुदेव प्रणाम आपके चरणों में। सारे तीर्थ धाम आपके चरणों में, हे गुरुदेव। स्वागत करूँ पर गुरु।